सिद्धिसंकल्प्याः ओम श्री श्रियै नमः भगवता श्रीवत्सरान्तपुष्टाङ्गैश्वरेन्द्रभूतानां काम्योऽह्वैर्नमर्पयामि कुङ्कुमादिविलेपनं समर्पयामि ओम सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः शक्रं प्रचोदयात् ओम सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः शक्रं प्रचोदयात् ओम सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः शक्रं प्रचोदयात् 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 श्रीरामचन्द्रावरदा भवतु फलनैवेद्यं निवेदयामि या फलिनी या फलपुष्पाया संस्कृतिः बृहस्पति पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम वेन्द्राय नमः ओम हरे नमः ओम श्रीकृष्णाय नमः ओम रामाय नमः जानकी वल्लभाय नमः सदा हनुमदाय नमः ओम हरिये नमः ओम सुवर्णस्वजे नमः ओम रजतस्वजे नमः ओम चन्द्राय नमः ओम गणपतये नमः ओम लक्ष्मी नमः ओम अनुपगामिन्ये
ओम षाड्भुर्णपूर्णायै नमः ओम त्रयन्तरूपायै नमः ओम आत्मानगामिन्यै नमः ओम एकयोग्यायै नमः ओम अशून्याभावकृत्यै नमः ओम तेजप्रभाविन्यै नमः ओम भाग्यभावकभावायै नमः ओम आत्माभाव्यायै नमः ओम कामधुवे नमः आत्मभुवे नमः ओम दिव्यायै नमः ओम भावाभावमय्यै नमः ओम वेद्यवेदकवाविन्यै नमः ओम जगत्कुटिम्बिन्यै नमः ओम अखिलाधारायै नमः ओम कामविजृम्भिन्यै नमः ओम पंचकृत्यकर्यै नमः ओम पंचशक्तिमय्यायै नमः ओम आत्मवल्लभायै नमः ओम भावाभावानुगायै नमः ओम सर्वसम्मतायै नमः आत्मोपयोगिन्यै नमः ओम प्रदक्षारिण्यै नमः ओम सौम्यायै नमः ओम सौम्यरूपविवस्त्रायै नमः आदित्यान्तरायै नमः ओम देव्यै नमः ओम भावाभाव्य स्वरूपिण्यै नमः ओम महाविभूत्यै नमः ओम समतान्धरायै नमः ओम ज्योतिर्गणेश्वर्यै नमः ओम सर्वकार्याकर्यै नमः ओम अग्रतास्तायै नमः ओम आज्ञासमविभक्ताङ्गायै नमः ओम ज्ञानानन्दक्रियामयायै नमः ओम स्वतन्त्ररूपायै नमः ओम देवोरस्थितायै नमः ओम तद्धर्मधर्मिण्यै नमः ओम सर्वमूर्तेश्वर्यै नमः ओम भूतमात्रे नमः आत्ममोहिन्यै नमः ओम सर्वाङ्गसुन्दर्यै नमः ओम सर्वव्यापिन्यै नमः ओम विमुक्तिदायिन्यै नमः प्राप्तयोगिन्यै नमः ओम भक्तिगम्यायै नमः ओम संसारकारिण्यै नमः ओम धर्मार्थसाधिन्यै नमः ओम व्योमनिलयायै नमः व्योम विग्रहाय नमः ओम पंचव्योममध्ये नमः ओम रक्षव्यावृत्यै नमः ओम प्राप्यपूरिण्यै नमः ओम आनन्दरूपाणाय नमः सर्वार्थशालिन्यै नमः काराय नमः हेममालिन्यै नमः ओम रत्नरत्नायै नमः ओम भद्रपीठाय नमः ओम वेदिन्यै नमः ओम रजतस्वजाय नमः ओम स्वाज्ञाकार्यपराय नमः ओम नित्याय नमः ओम सुरभ्यै नमः व्योमचारिण्यै नमः ओम योगक्षेमवहाय नमः ओम सर्वसुलभाय नमः ओम इच्छाक्रियात्मिकाय नमः ओम करुणाग्रातमुखाय नमः ओम कमलाक्षे नमः ओम शिशिप्रभाय नमः ओम कल्याणदायिन्ये नमः ओम कल्याय नमः कलिकल्मषनाशिन्ये नमः प्रज्ञापरिमिताय नमः आत्मानुपरूपाय नमः सत्योपचित्याय नमः मनोज्ञानगम्याय नमः नित्यमुक्तात्मसेविन्ये नमः ओम कर्तुशक्त्यै नमः सुगावाहनाय नमः भोक्तुशक्त्यै नमः गुणप्रियाय नमः ओम ज्ञानशक्त्यै नमः ओम नवभौम्याय नमः निर्विकल्पाय नमः निरामायाय नमः अकलङ्काय नमः अमृताधाराय नमः महाशक्त्यै नमः कासिन्यै नमः ओम महानन्दाय नमः निस्सङ्कल्पाय नमः निराश्रयाय नमः एकस्वरूपाय नमः त्रिधाय नमः द्विविधाय नमः ओम संख्यातीताय नमः ओम निरञ्जनाय नमः आत्मसक्ताय नमः ओम नित्यसुते नमः पराशक्त्यै नमः ओम पूजिताय नमः नित्यशान्ताय नमः निस्तरङ्गाय नमः ओम नमः ओम सर्वकाय नमः कृष्णमानाय नमः ओम सर्वसाय नमः ओम वेद्याय नमः ओम ईशाय नमः ओम नारायणाय नमः ओम विकाराय नमः ओम सिद्धाय नमः तदात्माय नमः ओम सदाय नमः येति नमः ओम भवानी नमः ओम आनन्दाय नमः ओम विश्वोपति नमः
स्वादिजायिन्ये नमः व्योम ब्रह्माय नमः ओम चतुराय नमः पूर्णकामाय नमः महेश्वरी नमः सुभाक्ष्याय नमः वादिकाय नमः सत्यकदनाय नमः सर्वपालिन्ये नमः लक्ष्यमानाय नमः लक्ष्मयन्ते नमः जगज्येष्ठाय नमः ओम शुभावहाय नमः ओम जगत्प्रतिष्ठाय नमः भुवनवर्ते नमः गूढप्रभावर्ते नमः क्रियायोगात्मिकाय नमः मूर्त्यै नमः वृद्धाभ्यस्ताय नमः महाक्रमाय नमः परमदिवे नमः प्रदामाजाय नमः ओम परमस्ताय नमः समलक्षणाय नमः तुल्यवृत्ताय नमः समायते नमः ओम मोदमानाय नमः कर्मजाय नमः प्रियज्येष्ठाय नमः तुल्यशीलाय नमः ओम वरदाय नमः कमलारूपिण्ये नमः समग्रलक्षणाय नमः अनन्ताय नमः तुल्यमूर्त्यै नमः ओम सनातन्ये नमः महार्घ्ये नमः ओम सत्यसंकल्पाय नमः ब्राहुत्ये नमः ओम परमेश्वरी नमः जगन्नाथे नमः सूत्रवत्ये नमः ओम बुद्धदात्रे नमः ओम शक्त्ये नमः ओम महाविलासाय नमः सावित्रे नमः प्रधानाय नमः सर्ववासिन्ये नमः ओम नानावृषे नमः गोविदाय नमः ओम सर्वज्ञानाय नमः पुण्यकीर्तनाय नमः ओम भूतत्रयाय नमः ओम ऋषिकेश्वरी नमः अशोकाय नमः वाजिवारिकाय नमः ब्रह्मात्मिकाय नमः पुण्यजनिन्ये नमः ओम सत्यकामाय नमः सवादिवे नमः हिरण्यगर्भाय नमः ओम गंभीराय नमः गोधूल्ये नमः कमलादनाय नमः ओम चित्रबोधाय नमः मुदिन्ये नमः वैजयन्त्ये नमः मनोजवाय नमः लक्ष्मी नमः ओम स्वस्तिकर्ये नमः राज्यलक्ष्मी नमः सत्ये नमः जयलक्ष्मी नमः ओम श्री नमः मालिन्ये नमः ओम माधवप्रियाय नमः पद्मगर्भाय नमः वेदवत्ये नमः विमुक्त्याय नमः परमेश्वर्ये नमः सुवर्णविन्दवे नमः ओम महात्मे नमः महायोगप्रियाय नमः अनगाय नमः पद्मेसुदाय नमः वेदमयी नमः मुदाय नमः जयावाहिन्ये नमः संहात्ये नमः निर्मिताय नमः ज्योतिषे नमः उदयन्त्ये नमः निमित्तोत्सवाय नमः रुद्रवन्द्याय नमः सिन्धुमत्ये नमः वेदमात्रे नमः मधुप्रदाय विष्णुम्भराय नमः हैमावत्ये नमः समुद्राय नमः इच्छावाहिन्ये नमः अनुकालाय नमः विष्णुमत्ये नमः शुभकोट्ये नमः सुपेहलाय नमः गर्मोदयाय नमः धर्मदेव्याय नमः ओम देवभोग्याय नमः महाभोग्याय नमः प्रतिज्ञाय नमः पूर्णायुष्यवन्ये नमः ओम सुवर्णार्जितपत्याय नमः भोगिन्ये नमः भोगदायिन्ये नमः मधुप्रदाय नमः मुक्तमावन्ये नमः ओम गायत्ये नमः ओम कमलोद्भवाय नमः ओम विदित्यप्रियाय नमः ओम पद्मनिष्ठाय नमः वरिष्ठाय नमः कमलीक्षणाय नमः ओम पद्मप्रियाय नमः सुप्रसन्नाय नमः ओम प्रमोदाय नमः ओम प्रियब्रह्मोय नमः विश्वभूषाय नमः ओम कान्तिमत्ये नमः कृष्णाय नमः ओम वीणारोस्काय नमः ओम रोचिष्कर्ये नमः ओम सर्वप्रकाशाय नमः ओम शोभमानविहंगाय नमः ओम देवांगस्ताय नमः ओम परिणत्ये नमः ओम कामस्ताय नमः महात्ये नमः युगलाय नमः उत्पलानावाय नमः आदिजमन्ये नमः वर्णवन्ये नमः ओम सनिष्ठाय नमः पद्मलयाय नमः अध्यक्षे नमः पद्मगन्धिन्ये नमः पद्मवर्णाय नमः काम्याय नमः चन्द्रिकाय नमः चारुगोविन्ये नमः गतिसूषाय नमः पद्मवधुराय नमः भूतवालिन्ये नमः क्षयाय नमः सर्वमातृकाय नमः गन्धात्मिकाय नमः हृदिकाय नमः चित्रमूर्त्यै नमः सुमध्यमाय नमः ओम मृदुश्रोण्ये नमः ओम सौम्याय नमः शुभप्रियाय नमः विष्णुचित्ते नमः सिद्धार्थाय नमः धर्मधन्ये नमः इंद्राभाय नमः ओम महागम्ये नमः सिद्धवर्णाय नमः ओम सिद्धवर्णाय नमः ओम भागवत्ये नमः ओम भाय नमः महाअक्षरे नमः सत्याय नमः सर्वासाय नमः गुरुश्री नमः गुरुश्री नमः गुरुदेवाय नमः देवाय नमः परमात्माय नमः हरिकाय नमः कमलाय नमः सेवत्वाय नमः कलाप्ये नमः रूपाय नमः मंगलदेवताय नमः ओम संहारविद्ये नमः प्रबलाय नमः निरुपालय नमः परावराय नमः उत्तारिण्ये नमः
कारयन्त्यै नमः शाश्वत्यै नमः समतिञ्जयाय नमः महात्र्यै नमः ओं हाजहत्तीर्यै नमः ओं योगश्रियै नमः सिद्धिसाधिन्यै नमः ओं पुण्यश्रियै नमः ओं पुण्यलीलायै नमः ओं ब्रह्मश्रियै नमः ब्रह्मप्रियाय नमः राजश्रियै नमः राजकलितायै नमः ओं बलश्रियै नमः स्वर्गदायिन्यै नमः देवश्रियै नमः अद्भुतकथायै नमः वेदश्रियै नमः कृतिमार्गिन्यै हृदयाङ्गमायाय नमः मृदसञ्जीविन्यै नमः ओं रुद्राय नमः ओं चन्द्रिकायै नमः सर्वतोमुख्यै नमः सर्वोत्तमायै नमः मित्रविन्धाय नमः मैथिल्यै नमः प्रियदर्शनाय नमः सत्यभामाय नमः वेदविद्याय नमः सीताय नमः प्रणवकोटिन्यै नमः ओं मूलप्रकृत्यै नमः ओं ईशानाय नमः शिवदाय नमः दीप्रदीपिन्यै नमः अभिप्रियाय नमः स्वरावृत्यै नमः रत्विन्यै नमः सर्वरक्षणाय नमः गन्धार्विन्याय नमः भगवत्यै नमः रत्मगर्भाय नमः भवभावाय नमः विष्णुदुर्गाय नमः महाबलाय नमः मदयन्त्यै नमः लोकदारिण्यै नमः दृश्याय नमः सर्वनिष्पन्दिन्यै नमः देवसेनाय नमः प्रदाय नमः वसुदाय नमः मुख्यमातृकाय नमः क्षीरोदराय नमः दुतमये नमः ओं सिंहात्यै नमः ओं यज्ञदक्षिणाय नमः ओं योगनिद्राय नमः योगरताय नमः ब्रह्मचर्याय नमः ओं दुरत्यसुत्यै नमः ओं सिद्धे नमः विदयाय नमः सूर्यज्वलाय नमः व्ययाय नमः वान्यै नमः गौरी नमः इन्दिराय नमः लक्ष्मी नमः ओं वेदाय नमः सिद्धाय नमः सरस्वत्यै नमः दुर्गाय नमः स्वाहाय नमः दुर्गाय नमः वसुविद्याय नमः धृत्यै नमः सहाय नमः निष्ठाय नमः इष्ठाय नमः तुटे नमः दात्रे नमः सुदाय नमः रक्षोज्ञाय नमः अजाय नमः अमृताय नमः रसवाय नमः ओं भारत्यै नमः इडाय नमः कीरधिये नमः केवलाय नमः आत्मदाय नमः यस्यै नमः तस्यै नमः शुद्धे नमः स्मिताय नमः ओं तस्यै नमः नीलाय नमः राधाय नमः अमृताय नमः परदुर्यात्मदाय नमः हरियै नमः गुरुवे नमः कामेश्वरी नमः कामिन्यै नमः योगशोकविनाशिन्यै नमः मायाशक्त्यै नमः रसगणाय नमः नर्मदाय नमः गोकुलाश्रयाय नमः अर्थप्रभाय नमः गते वात्सल्याय नमः इन्दुप्रभाय नमः अद्भुताय नमः श्रीयै नमः अग्राप्रभाय नमः नारायणाय नमः सुप्रदाय नमः शुभाय नमः प्राकाराय नमः गौराजयाय नमः विष्णुदेवी नमः विष्णुप्रदाय नारायण नमः तारितुं देवाय नमः सर्वोपद्रवाय नमः दुर्गाय नमः काली नमः विश्वात्मिकाय नमः अधिकारिकाय संपन्नाय नमः भुवनेश्वरी नमः महालक्ष्मी नमः श्रीदेवी नमः श्रीभूदेवी नमः श्रीलादेवी नमः तेरामानुजाय नमः श्रीमद्वरवरमणे नमः स्वाचार्येभ्यो नमः पूर्वाचार्येभ्यो नमः समस्त परिवाराय सर्वदिव्यमंगल विग्रहाय श्रीमते नारायणाय नमो नमः नानाविध परिमलपत्र पुष्पाक्षतानि समर्पयामि धूपमा शुद्धाचमनीयं समर्पयामि आवक्कुनन्द मुगवे मुगवे भूता पुनात्मा मुनन्द ब्रह्मणा ब्रह्मभूता पुनात्मा अमानुजाय नमः दयापात्रं देवत्यादिमारणवम् इन्द्रप्रवरं वन्दे रम्यजामातरं महिं लक्ष्मीनाथसमारम्भां नाथयामूलमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमुक्तपदां सदैवरुक्मा यामो हतस्त्रानुमाय मेने अस्मद्गुरोर्भगवतोऽस्ते रामानुजस्य चरणौ शरणं प्रपद्ये मातापिता युनयस्तनया विभूतिः सर्वं यदेव नियमेन पदन्वयानाम् आद्यस्य नः कुलपतेरकुलाभिरामं श्रीमत्तदङ्गजलं प्रणमामि मूर्ध्ना भूतं दरश्रहदात्मयपट्टनाथ
योगिवाहान् भक्तांग्रेण परकालेन्द्र मिश्रान् श्रीमत्परान्ते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते नमस्ते गरुडारूढे ओलासुरभयङ्करी सर्वपापहरे देवी महाभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते मन्त्रमूर्ते सा देवी महालक्ष्मी नमोऽस्तुते आद्यासरहिते देवी आद्य महाशक्ति नमोदये महापापहरे देवी महालक्ष्मी नमोऽस्तुते प्रकटरूपिणी परमेश्वरी जगन्माता महालक्ष्मी नमोऽस्तुते अलङ्कारपुष्टे जगत्से जगन्माता महालक्ष्मी नमोऽस्तुते महानमोदे राज्यं प्राप्नोति सर्वजः एककाले वने नित्यं महापापविनाशनं विकाले हवते नित्यं धनधान्यसमन्वितं विकालं हवते नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नवरदा शुभा सुमनसवन्दितसुन्दरि माधवी चन्द्रसहोदरि हेममये मुनिगणमण्डुलवासिनि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते सूदनकामिनि आदिलक्ष्मी सदा पालय माम् आदिलक्ष्मी सदा पालय माम् वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मण्डलनिवासिनि मन्त्रन्ते मङ्गलकारिणि नम्बुजवासिनि देवगणासुरपालयुते जय जय हे मधुसूदनकामिनि आज्ञलक्ष्मी सदा पालय माम् आज्ञलक्ष्मी सदा पालय माम् जय वरवति मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि प्राप्तनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि जयलक्ष्मी सदा पालय माम् जयलक्ष्मी सदा पालय माम् जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शासनमये प्रगतजगुरन्तपदाम्योगनुते परिजनपण्डितलोकनुते हरिहर ब्रह्मसुपूजितसेवित तापनिवारिणि पालयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मीरूपिणि पालय माम् गजलक्ष्मीरूपिणि पालय माम् ऐकघवाणि मोहिनि चक्रिणि राघविवर्धिनि ज्ञानमये गुणगणवारधि लोकहितैषिणि स्वसप्तभूषितगाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मी सदा पालय माम् सन्तानलक्ष्मी सदा पालय माम् जय कमलासिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूपित भूषितवासितवाद्यनुते कनकधरास्तुतिवैभववन्दित शङ्करदेशिकमान्यप्रदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मी सदा पालय माम् विजयलक्ष्मी सदा पालय माम् प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमाहुतहस्यमुखे नवनिधिदायिनि परिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदनकामिनि विद्यालक्ष्मी सदा पालय माम् विद्यालक्ष्मी सदा पालय माम् धिमि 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 दुन्दुभिनादसुपूर्णमये घुम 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 घुम
రామపహర్తారం ధాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. జై శ్రీమన్నారాయణ. ప్రియ భగవద్బంధువులారా, ఈరోజు నుండి శరన్నవరాత్రి ఉత్సవాల సందర్భంగా మన ఇందూరు నగరంలో వెలిసినటువంటి శ్రీ సీతారామచంద్రస్వామి వారి యొక్క ఆలయంలో మహాలక్ష్మీదేవికి ఈ శరన్నవరాత్రుల ఉత్సవాలు అత్యంత వైభవపేతంగా జరుగుతూ ఉంటాయి. ఈ రోజున మొదటి రోజున ఉదయం అమ్మవారికి నవకలశ స్నాపన చేసుకొని తిరుమంజన కార్యక్రమం, అభిషేక కార్యక్రమం చేసుకోవడం జరిగింది. ఆ తర్వాత అమ్మవారిని చక్కగా అలంకారం చేసుకొని పట్టుబట్టలు,
ఆభరణాలన్నీ కూడా అలంకారం చేసుకొని అమ్మవారిని దర్శించుకొని ఆ తర్వాత 9:30 విశ్వక్సేన ఆరాధన పుణ్యావాచన కార్యక్రమం చేసుకొని దీక్ష ఈ శరన్నవరాత్రుల్లో ఇక్కడ ఉన్నటువంటి భక్తులందరూ కూడా దీక్ష తీసుకొని అమ్మవారి యొక్క అనుగ్రహాన్ని పొంది ఈ నవరాత్రులన్నీ కూడా ఉదయము సాయంకాలం జరిగే విశేషమైన పూజా కార్యక్రమంలో పాల్గొంటూ అమ్మవారి యొక్క అనుగ్రహాన్ని పొందుతారు. అలా ఈ ఉత్సవాలలో అమ్మవారికి లక్ష్మీనారాయణ కళ్యాణ మహోత్సవము, అలాగే శ్రీ లక్ష్మీనారాయణ హోమ కార్యక్రమాలు, మరి రోజు కూడా ఉదయము సాయంకాలము కుంకుమార్చన కార్యక్రమాలు జరుగుతూ ఉంటాయి. ఉదయం 9:30 మరియు సాయంకాలం 6:30 సహస్ర నామములతో కుంకుమార్చన కార్యక్రమం, పుష్పార్చన కార్యక్రమాలు జరుగుతాయి. ఇటువంటి కార్యక్రమంలో అందరూ పాల్గొని అమ్మవారి యొక్క అనుగ్రహం పొందాలని మా యొక్క ప్రార్థన. జై శ్రీమన్నారాయణ. ఇందూరు నగర ప్రజలకు మా సుభాష్ నగర్ రామాలయం తరఫున ఈ శరన్నవరాత్రి ఉత్సవాలకు ప్రారంభోత్సవం సందర్భంగా రామాలయంలో ఈరోజు లక్ష్మీ అమ్మవారికి ప్రథమ రోజు అభిషేకము, కుంకుమార్చన, పుష్పార్చన యథా విధిగా బ్రాహ్మణ సమేతంగా జరపడం జరిగింది. ఇలాగే 9 రోజులు రోజు ఒక విధంగా అమ్మవారు అలంకారంతో 9 రోజులు జరుగుతాయి. అలాగే షమీ పూజ కూడా దసరా రోజు ఉదయం జమ్మి చెట్టు పూజ ఉంటుంది, సాయంత్రం జమ్మి చెట్టు పూజ చేసి అందరికీ వితరణ జరుగుతుంది. అలాగే ఈ అవకాశాన్ని అందరు భక్తులు వినియోగించుకొని రామాలయంలో జరిగే పూజలన్నింటికి విచ్చేసి పూజించుకోవాల్సిందిగా కోరుచున్నాము.